श्रीमद्भागवते अष्टमस्कन्धे अथ एकादशोऽध्यायः श्रीशुक उवाच अथो सुरा प्रत्युपलब्धचेतसः परस्य पुंसः परयानुकम्पया जघ्नुर्भृशं शक्रसमीरणादयः तांस्तान् रणेयैरभिसंहता पुरा वैरोचनाय संरब्धो भगवान् पाकशासनः उदयच्छद्यदा वज्रम् प्रजाहाहेति चुक्रुषुः वज्रपाणिस्तमाहेदम् तिरस्कृत्य पुरस्थितम् मनस्विनम् सुसम्पन्नम् विचरन्तम् महामृधे नटवन्मूढमायाभिः मायेषान्नो जिगीषसि जित्वा बालान् निबद्धाक्षान् नटो हरति तद्धनम् आरुरुक्षन्ति मायाभिः उत्सिसृप्सन्ति ये दिवम् तान् दस्योन्विदुनोम्यज्ञान् पूर्वस्माच्च पदाधदग सोऽहम् दुर्मायिनस्तेऽध्य वज्रेण शतपर्वणा शिरो हरिष्ये मन्दात्मन् घटस्वज्ञातिभिः सह बलिरुवाच सङ्ग्रामे वर्तमानानाम् कालचोदितकर्मणाम् कीर्तिर्जयो जयो मृत्युः सर्वेषाम् स्युरनुक्रमात् तदिदम् कालरशनम् जना पश्यन्ति सूरयः न हृष्यन्ति न शोचन्ति तत्र योऽयमपण्डिताः न वयम् मन्यमानानाम् आत्मानम् तत्र साधनम् गिरोवसाधुशोच्यानाम् गृह्णीमो मर्मताडनाः श्रीशुक उवाच इत्याक्षिप्य विभुम् वीरो नाराचैर्वीरमर्दनः आकर्णपूर्णैरहनद् आक्षेपैराहतम् पुनः एवम् निराकृतो देवो वैरिणा तथ्यवादिना नामृष्यत्तदधिक्षेपम् स्तोत्राहत इव द्विपः प्राहरत्कुलिशम् तस्मै अमोघम् परमर्दनः स यानोऽन्यपतद्भूमौ छिन्नपक्ष इवाचलः सखायम् पतितम् दृष्ट्वा जम्भो बलिसखः सुहृत् अभ्ययात् सौहृदम् सख्युः हतस्यापि समाचरन् ससिंहवाह आसाद्य गदामुद्यम्य रंहसा जत्रावताडयच्छक्रम् गजम् च सुमहाबलः गदाप्रहारव्यथितो भृशम् विह्वलितो गजः जानुभ्याम् धरणीम् स्पृष्ट्वा कश्मलम् परमम् ययौ ततो रतो मातलिना हरिभिर्दशशतैर्वृतः आनीतो द्विपमुत्सृज्य रथमारुरुहे विभुः तस्य तत्पूजयन् कर्म यन्तुर्दानवसत्तमः शूलेन ज्वलता तम् तु स्मयमानो हनन् मृधे सेहेरुजम् सुदुर्मर्शाम् सत्त्वमालम्ब्य मातलिः इन्द्रो जम्भस्य संक्रुद्धो वज्रेणापाहरच्छिरः जम्भम् श्रुत्वा हतम् तस्य ज्ञातयो नारदादृशेः नमुचिश्च बलपाकः तत्रापेतुस्त्वरान्विताः वचोऽभिपरुषैरिन्द्रम् अर्दयन्तोऽस्य मर्मसु शरैरवाकिरन्मेघाः धाराभिरिव पर्वतम् हरीन् दशशतान्याजौ हर्यश्वस्य बलशरैः तावद्भिरर्दयामास युगपल्लघुहस्तवान् शताभ्याम् मातलिम् पाको रथम् सावयवम् पृथक् सकृत्सन्धानमोक्षेण तदद्भुतमभूद्रणे नमुचि पञ्चदशभिः स्वर्णपुङ्कैर्महेषुभिः आहत्य विनदत्सङ्ख्ये सतो य इवतो यदघ सर्वतः शरकूटेन शक्रम् सरथसारथिम् छादयामासुरसुराः
प्रावृट सूर्यमिवाम्बुदाः अलक्षयन्तस्तमतीव विह्वलाः विचुक्रुषुर्देवगणा सहानुगाः अनायका शत्रुबलेन निर्जिताः वणिक्पथा भिन्न नवो यथार्णवे ततस्तु राषाढिषु बद्ध पञ्चराद् विनिर्गतः साश्वरतद्वजाग्रणीः बभौ दिशकम् पृथिवीम् च रोचयन् स्वतेजसा सूर्य इव क्षपात्यये निरीक्ष्य पृथनाम् देवः परैरभ्यर्दिताम् रणे उदयच्छद्रिपुम् हन्तुम् वज्रम् वज्रधरोरुषा सतेनैवाष्टधारेण शिरसि बलपाकयोः ज्ञातीनाम् पश्यताम् राजन् जहार जनयन् भयम् नमुचिस्तद्वधम् दृष्ट्वा शोकामर्षरुषान्वितः जिगाम् सुरिन्द्रम् नृपते चकार परमोद्यमम् अश्वसारमयम् शूलम् घण्टावद्देमभूषणम् प्रगृह्याभ्यद्रवत् क्रुद्धो हतोऽसीति वितर्जयन् प्राहिणो देवराजाय निनदन् मृगराडिव तदापतद्गगनतले महाजवम् विचिच्छिदे हरिरिषुभिः सहस्रधा तमाहनन् नृपकुलिशेन कन्दरे रुषान्वितस्त्रिदशपतिः शिरोहरन् नतस्य हि त्वचमपि वज्र ऊर्जितो बिभेदयः सुरपतिनौजसेरितः तदद्भुतम् परमतिवीर्यवृत्रभित् तिरस्कृतो नमुचिशिरोदरत्वचा तस्मादिन्द्रो बिभेच्छत्रोः वज्रप्रतिहतो यतः किमिदम् दैवयोगेन भूतम् लोकविमोहनम् येन मे पूर्वमद्रीणाम् पक्षच्छेदप्रजात्यये कृतो निविशताम् भारैः पतत्रै पतताम् भुवि तपःसारमयम् त्वाष्ट्रम् वृत्रो येन विपाटितः अन्ये चापि बलोपेताः सर्वास्त्रैरक्षतत्वजः सोऽयम् प्रतिहतो वज्रो मया मुक्तो सुरेल्पके नाहम् तदा ददे दण्डम् ब्रह्म तेजोऽप्यकारणम् इति शक्रम् विशीदन्तम् आहवागशरीरिणी नायम् शुष्कैरथो नार्द्रैः वधमर्हति दानवः मयास्मै यद्वरो दत्तो मृत्युर्नैवार्द्रशुष्कयोः अतोऽन्यश्चिन्तनीयस्ते उपायो मघवन् रिपोः ताम् दैवीम् गिरमाकर्ण्य मघवान् सुसमाहितः ध्यायन् फेनमथा पश्यद् उपायमुभयात्मकम् न शुष्केण न चार्द्रेण जहार न मुचे शिरः तम् तुष्टुवुर्मुनिगणाः मालिश्चावाकिरन् विभुम् गन्धर्वमुख्यौ जगतुः विश्वावसुपरावसु देवदुन्दुभयो नेदुः नर्तक्यो न ऋतुर्मुदा अन्येप्येवम् प्रतिद्वन्द्वान् वाय्वग्निवरुणादयः सूदयामासुरस्त्रौघैः मृगान् केसरिणो यथा ब्रह्मणा प्रेषितो देवान् देवर्षिर्नारदो नृप वारयामास विबुधान् दृष्ट्वा दानवसंक्षयम् नारद उवाच भवद्भिरमृतम् प्राप्तम् नारायण भुजाश्रयैः श्रिया समेधिता सर्वे उपारमत विग्रहात् श्रीशुक उवाच संयम्यमन्युसंरम्भम् मानयन्तो मुनेर्वचः उपगीयमानानुचरैः ययुः सर्वे त्रिविष्टपम्
வசிஷ்டாரணே தஸ்மின் நாரதானுமதேன தே பலிம் விபன்னமாதாய அஸ்தம் கிரிமுபாகமன் தத்ராவினஷ்டாவயவான் வித்யமான சிரோதரான் உஷனா ஜீவயாமாச சஞ்சீவின்யாஸ்வவித்யயா பலிஷ்சோஷனசாஸ்பிருஷ்டக பிரத்யாபன்னேந்திரியஸ்மிருதிஹி பராஜிதோபி நாகித்யத் லோக தத்துவ விசக்ஷணக. இதி ஸ்ரீமத் பாகவதே மஹாபுராணே பாரமஹம்ஸ்யாம் சம்ஹிதாயாம் அஷ்டமஸ்கந்தே தேவாசுர சங்கிராமே ஏகாதசோத்யாயக.